Jai Shri Krishna. This video is the part of Gita Olympiad 2025. भगवत गीता पठन अध्याय 13. माझे नाव विनय कुलकर्णी. ओम श्री परमात्मने नमः. अथ त्रयोदशोऽध्यायः. श्रीभगवान् उवाच. इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते. एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञै चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यतज्ज्ञानं मतं मम. तत्क्षेत्रं यच्चादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तस्मासेन मे शृणु. ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्. ब्रह्मसूत्रपदैश्चेय हेतुमाद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च. इन्द्रियाणि दशैकञ्च पञ्चचन्द्रेयगोचराः. यच्छा द्वेषसुखं दुःखं सङ्गात्से चेतना धृतिः. एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. अमानित्वमिदं भित्वम् अहिंसा क्षान्तिरार्जवम्. आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च. जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम्. असक्तिरणभिष्वङ्गः पुत्रदारगृहादिषु. नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु. मयि चानन्ययोगेन भक्तिरव्यभिचारिणी. विभक्तिदेशसेवित्वम् अरतिर्जनसंसदि. अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्. एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा. ज्ञेयं यत् प्रवक्ष्यामि यज्ञात्वामृतमुच्यते. अनादिमत्परं ब्रह्म न सदुच्यते. सर्वतः पाणिपादं तत् सर्वतोक्षिभिरोमुखम्. सर्वतः श्रुतिमल्लोके सर्वभारुत्यतिष्ठति. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. असक्तं सर्वभूश्चैव निर्गुणं गुणभोक्त च. बहिरन्तश्च भूतानाम् अचरञ्चरमेव च. सूक्ष्मत्वात् तदिर्विज्ञेयं दूरस्थं चान्तिके च तत्. अविभक्तं च भूतेषु विभक्तमिव च स्थितं. भूतभर्तृ च सज्ञेयं ग्रासिष्णु प्रभविष्णु च. ज्योतिषामपि तज्ज्योति तमसः परमुच्यते. ज्ञानैज्ञेयं ज्ञानगम्यम् इति सर्वस्य विष्ठितम्. इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः. मद्भक्त एतद्विज्ञाय मद्भक्त
मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोश्च सद्यो निजनन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ज्ञानेनात्मानि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातिरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्त्यं पश्यति स पश्यति समं पश्यन्नि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यन्ति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वत्रिर्गुणात्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे यथात्मा नोपलिप्यते यथा प्रकाशप्रत्येककृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णार्पणमस्तु। जय श्री कृष्ण। This video is the part of गीता Olympiad 2025. माझे नाव विनय कुलकर्णी. जय श्री कृष्ण.